गोंदावले। अरे रिकॉर्डिंग शुरू हो गया माता जी? ओके, एंड में करूंगा वो, नो प्रॉब्लम। सो वी विल लर्न पांडुरंग अष्टकम straight away. All of you repeat after me. महायोगपीठे महायोगपीठे तटे तटे भीमरथ्यां भीमरथ्यां वरं वरं पुंडरीकाय पुण्डरीकाय दातुं दातुं मुनीन्द्रैः मुनीन्द्रैः समागत्य समागत्य तिष्ठन्तं तिष्ठन्तम् आनन्दकन्दम् आनन्दकन्दम् परब्रह्मलिङ्गं परब्रह्मलिङ्गम् भजे पाण्डुरङ्गम्. भजे पाण्डुरङ्गम्। Last line will be repeated in all the stanzas. We learn now line by line. महायोगपीठे तटे भीमरथ्यां महायोगपीठे तटे भीमरथ्यां वरं पुंडरीकाय दातुं मुनीन्द्रैः वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तम् आनन्दकन्दम् समागत्य तिष्ठन्तम् आनन्दकन्दम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। महायोगपीठे तटे भीमरथ्यां वरं पुंडरीकाय दातुं मुनीन्द्रैः. महायोगपीठे भीमरथ्यां वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तम् आनन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. समागत्य तिष्ठन्तम् आनन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। Entire shloka. महायोगपीठे तटे भीमरथ्यां वरं पुंडरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तम् आनन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. महायोगपीठे भीमरथ्यां वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तम् आनन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। Meaning देखेंगे. I reverentially bow down to Shri Panduranga in the seat of great yoga, Mahayoga Pitha at Pandharpur by the banks of the river Bhimarathi has become Panduranga. He has come to give boons to Pundarika. He has come along with the great Munis. Having arrived, he is standing like a source of great bliss of Parabrahman. I worship that Panduranga, who is the veritable image or lingam of Parabrahman. एक बार पूरा श्लोक गाकर बता रहा हूं और बाद में हम लाइन बाय लाइन सीखेंगे. महायोगपीठे तटे भीमरथ्यां वरं पुंडरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तम् आनन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. Sorry, I have taken another tune. Kumud Mataji, can you sing Nityananda Ashtakam tune? कुमुद माता जी नहीं है? Yes, Hare Krishna. Just now I don't have Nityananda Ashtakam. नहीं ये उसमें गा के दिखाओ. Yes, हाँ. महायोग पीठे तटे भीमरथ्यां
वरं पुण्डरीकाय दातुं मुनीन्द्रे समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. Mataji, you sang in the same way I sang. So Nityananda Ashtakam tune ye nahi hai. Actually, I wanted 2 or 3 times to practice before recording starts, but somehow it started. Anyway. Can you pause, Mataji, this recording? Angel Mataji, it's not possible. Yes, Prabhuji, 1 minute. I remember it. शरत् चंद्र भ्रांतिं स्फुरत् अमल कांतिं गजगतिं हरि प्रेमोन्मत्तं द्रुत परमसत्त्वं स्मितमुखम् सदा दूर्ननेत्रं कराकलितवेत्रं कलिविदं भजे नित्यानन्दं भजन तरुकन्दं निरवधि महायोगपीठे तटे भीमरत्या वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. Anyway, we will learn this way, one more line by line. महायोगपीठे तटे भीमरत्याम् महायोगपीठे महायोगपीठे तटे भीमरत्याम् वरं पुण्डरीकाय दातुं मुनीन्द्रैः वरं पुण्डरीकाय दातुं मुनीन्द्रैः वरं पुण्डरीकाय दातुं मुनीन्द्रैः वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दम् समागत्य तिष्ठन्तमानन्दकन्दम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. हाई पिच से लो पिच तक जाता है. That is how Yes. these all 4 lines are there. नेक्स्ट क्लास में और फाइन ट्यून करेंगे. महायोगपीठे तटे भीमरत्या वरं पुण्डरीकाय दातुं मुनीन्द्रैः महायोगपीठे भीमरत्यां परं पुण्डरीकाय दातुं मुनीन्द्रैः महायोगपीठे तटे भीमरत्या वरं पुण्डरीकाय दातुं मुनीन्द्रैः महायोगपीठे तटे भीमरत्यां परं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्. पूरा श्लोक. महायोगपीठे तटे भीमरत्या वरं पुण्डरीकाय दातुं मुनीन्द्रैः
समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् योगपीठे तटे भीमरत्या परं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् One more time. महायोगपीठे तटे भीमरत्यां वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् योगपीठे तटे भीमरत्यां पुण्डरीकाय दातुं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् Hare Krishna. Let us learn the second verse. Tadidvasasam Neelameghavabhasam Ramamandiram Sundaram Chit Prakasham Varam Twishtikayam Samasyastapadam Samanyastapadam Parabrahmalingam Bhaje Pandurangam. Line by line. Tadidvasasam Neela Meghavabhasam Ramamandiram Sundaram Chitprakasham Varam Twishtikayam Samanyastapadam Parabrahmalingam Bhaje Pandurangam. Do line. Tadidvasasam Neela Meghavabhasam Ramamandiram Sundaram Chitprakasham Varam Twishtikayam Samanyastapadam Parabrahmalingam Bhaje Pandurangam. Pura Shlok. Tadidvasasam Neela Meghavabhasam Ramamandiram Sundaram Chitprakasham Varam Twishtikayam Samanyastapadam Parabrahmalingam Bhaje Pandurangam. Let us see the translation. I reverentially bow down to Sri Panduranga, whose garments are shining like lightning streaks against his blue cloud-like shining form, whose form is the temple of Devi Rama, that is Devi Lakshmi, beautiful and a visible manifestation of consciousness, who is the most excellent and an embodiment of boon giving for the devotees,
but is now standing on a brick, placing both his feet on it. I worship that Panduranga, who is the versatile image or lingam of Parabrahman. पूरा श्लोक एक बार गाता हूं, आपको सिर्फ सुनना है, बाद में लाइन बाय लाइन करेंगे। तडिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। अभी लाइन बाय लाइन। तडिद्वाससं नीलमेघावभासम् तडिद्वाससं नीलमेघावभासं तडिद्वाससं नीलमेघावभासम् भासवं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् रमामन्दिरं सुन्दरं चित्प्रकाशम् रमामन्दिरं सुन्दरं चित्प्रकाशम् रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां समन्यस्तपादम् वरं त्विष्टिकायां समान्यस्पादम् वरं त्विष्टिकायां समन्यस्तपादम् वरं त्विष्टिकायां समानस्पादम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। दो लाइन। तडिद्वाससं नीलमेघावभासं भ्रमामन्दिरं सुन्दरं चित्प्रकाशम् नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् तडिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् वरं त्विष्टिकायां समान्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् वरं त्विष्टिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् वरं त्विष्टिकायां समान्यस्पादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। पूरा श्लोक। तडिद्भाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् नीलमेघावभासं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तडिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्
भाषं मन्दिरं सुन्दरं प्रकाशं वरं कष्टिकायं समन्यस्तपादं सब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। श्लोका नंबर 3। प्रमाणं प्रमाणं भवाब्धेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् विधातुर वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पांडुरंगम। लाइन बाय लाइन। प्रमाणं भवाब्धेरिदं मामकानां प्रमाणं भवाधेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पांडुरंगम। दो लाइन। प्रमाणं भवाब्धेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् प्रमाणं भवाब्धेरिदं मामकानां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पांडुरंगम। विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पाण्डुरङ्गम्। पूरा श्लोक। प्रमाणं भवाब्धेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पांडुरंगम। प्रमाणं भवाब्धेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पाण्डुरङ्गम्। पूरा श्लोक गा के बता रहा हूं, एक बार सिर्फ सुन लो, बाद में लाइन बाय लाइन लेंगे। प्रमाणं भवाब्धेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिंगं भजे पांडुरंगम। लाइन बाय लाइन। प्रमाणं भवाब्धेरिदं मामकानां प्रमाणं प्रमाणं भवाब्धेरिदं मामकानां नितंब कराभ्यां धृतो येन तस्मात् नितंब कराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः
विधातु वसत्यै धृतो नाभिकोशः विधातुर्वसत्यै धृतो नाभिकोशः विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् ब्रह्मलिङ्गं भजे लिङ्गं भजे पाण्डुरङ्गम् पाण्डुरङ्गम् दो लाइन प्रमाणं भवाब्देरिदं मामकान नितम्बकराभ्यां धृतो येन तस्मात् प्रमाणं धृतो येन धृतो येन तस्मात् प्रमाणं भवाब्देरिदं मामकान नितम्बकराभ्यां धृतो येन तस्मात् प्रमाणं भवाब्देरिदं मामकानां नितम्बकराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् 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 पूरा श्लोक प्रमाणं भवाब्देरिदं मामकान नितम्बकराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्देरिदं नितम्बकराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्देरिदं मामकान नितम्बकराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्देरिदं मामकानां नितम्बकराभ्यां धृतो येन तस्मात् विधातुर्वसत्यै धृतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् वर्स नंबर 4 स्फुरत सूरत प्रभु जी 58 हो गया 958 हो गया Okay, I will revise the 3 verses. Let us revise. एक बार सुन लो सिर्फ. महायोगपीठे तटे भीमरत्यां वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तडिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशम् वरं त्विष्टिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् प्रमाणं भवाब्देरिदं मामकान नितम्बकराभ्यां धृतो येन तस्मात्
विधातुर्वसत्यै धृतो नाभिकोश परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण कृष्णा हरे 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 राम हरे राम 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 हरे हरे राम राम हरे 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 हरे